ॐ वासुदेवं ऋषिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वरागं पुण्डरीकाक्षं नरसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुं अनन्तम् अजमव्ययं नारायणं गदात्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेद्धारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं शक्रपाणिं कदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टधमनं भूगर्भं वीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपति श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेदं केशवं केशिसूदनं वरेण्यं वरदं विष्णुमानन्दं वसुदेवचं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यधनुसङ्काशं सूर्यायुधसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिं रूपरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थमजलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुं इति नाम सततं दिव्यं वैष्णवं कलुपावकं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं य पठेत् प्रदारुद्धाय च भवेत् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चान्द्रायण सहस्राणि कन्यादान शतानि च कवां लक्षसहस्राणि मुक्तिभागी भवेन्नर अश्वमेधायुधं पुण्यं बलं प्राप्नोति मानव श्रीविष्णुशतनामस्तोत्रम् ॐ नमो नारायणाय नमः।